श्रीमती रामानुजाय नमः। श्री वेंकटेश सहस्रनाम स्तोत्रम्। श्री वसिष्ठ उवाच भगवन् केन विधिना नामभिर्वेङ्कटेश्वरम् पूजयामास तं देवं ब्रह्मा तु कमलैः शुभैः। पृच्छामि तानि नामानि गुणयोग पराणि किं मुख्यवृत्तीनि किं ब्रूहि लक्षकाण्यतव हरिः। नारद उवाच नामान्यनन्तानि हरिः गुणयोगानि कानि चेत् मुख्यवृत्तीनि साङ्ख्यानि लक्षकाण्यपराणि स परमार्थैः सर्वसप्तैरेको ज्ञेयः परः पुमान् आदिमध्यान्तरहितः द्वव्यक्तो नन्तरूपप्रत् चन्द्रार्घवग्निवाद्याग्रहर्षाणि नपोति सः अनव्ययतिरेकाभ्यां सन्ति नो सन्ति यन्मतेः। तस्य देवस्य नाम्नां हि भारं गन्तुं हि कः क्षमः। तदापि सावितानानि वेङ्कटेशस्य कानि चेत् ब्रह्मगीतानि पुण्यानि तानि वक्ष्यामि सुव्रत। यदुच्चारणमात्रेण विमुक्तागः परं व्रजेत् वेङ्कटेशस्य नाम्नां हि सहस्रस्य ऋषिर्विधिः। छन्दोऽनुष्टब्दा देवः श्रीवत्साङ्गो रमापतिः बीजभूतस्तदोङ्कारो ह्रीं क्लीं शक्तिशकीलकम्। ॐ नमो वेङ्कटेशायेत्यादिर्मन्तरोऽत्र कथ्यते। ब्रह्माण्डगर्भः कवचमस्त्रं चक्रगदाधरः विनियोगो भीष्टसिद्धौ हृदयं सामकायनः। बाष्पञ्चन्द्रमसौ यदीयनयनयने भार्या यदीया रमा। यस्मात् विसृवसृढव्यभूत्यमिकुलं यत्यत्यानयुक्तं सत। नादो यो जगदां नगेन्द्रदुहिदुर्नाथोऽपि यद्भक्तिमान् तादो यो मदनस्यो दुरिदः तं वेङ्कटेशं भजे। ऊर्ध्वौ हस्तौ यदियौ सुररिपुदलिने विप्रदौ सङ्गचक्रे सेव्यावङ्क्रिस्वगीयावपि तदरो दक्षिणो यस्य बाणिः। धावन्मात्रं भवाप्तिं कमयति भजत मूरुको वामबाणिः। श्रीवत्साङ्गसलक्ष्मीर्यदुरसि लसदस्तं भजे वेङ्कटेशम्। इति ध्यायन् वेङ्कटेशं श्रीवत्साङ्गं रमापतिम्। वेङ्कटेशो वृपाक्ष इत्यारभ्य जपेत्क्रमात्। वेङ्कटेशो वृपाक्षो विश्वेशो विश्वभावनः विश्वसृट् विश्वसंहर्ता विश्वप्राणो विराट् वपुः।
शेषाद्रिनिलयो शेषभक्तदुगो क प्राणसनः शेषस्तुत्यः शेषसायि विशेषज्ञो विपुः स्वपुः विष्णुर्जिष्णुः स वर्धिष्णो रुद्र विष्णुः सहिष्णुगः ब्राजिष्णुः स क्रसिष्णुः स वर्धिष्णुः स परिष्णुगः कालयन्ता कालगोप्ता कालः कालान्तकोकिलः कालगम्यः कालगण्डवन्द्यः कालकलेश्वरः शम्भुः स्वयम्भूरम्भो जनाभिस्तम्भि दवारितिः अम्बोतिनन्दिनी जानिहि चोणाम्बो जपत्प्रभः कम्बुग्रीवः सम्बरारि रूपः सम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्ब क्रियातिगः गुणवान् गुणगम्यः गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत् सर्वसुगुणो गुणभासगः परेशः परमात्मा स परञ्ज्योतिः पराकदिः परं पदं वियद्वासाः पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसृट् ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यपरायणः सत्यव्रतार्थसन्तुष्ट सत्यरूपे च शाङ्गवान् सोगमप्राणहारि सानीतां नायोऽप्यधि सञ्चरः देवासुरवरस्तुत्यः पदन्मन्तरदरगः धन्वन्तरिः कच्छवाङ्गः भयोनिति विबन्तगः अमरामृतसन्तातातृधसम्मोहि नीवपुः अरमोघकमाया विरक्षः सन्तो हभञ्जनः हिरण्याक्षवितारी स यज्ञो यज्ञविभावनः यज्ञयोर्वीसमुत्तर्ता लीलाक्रोडः प्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्रः क्षमातरः गन्धर्वसापहरणः पुण्यगन्तो विचक्षणः करालवक्त्रः सोमार्गनेत्रः षड्गुणवैभवः श्वेतकोणिकूर्णितप्रूगुः कुर्कुरध्वनि विप्रमः त्राकियान्नीलकेशि स जाक्रदम्बुजलोचनः गृणावान् कृणिसम्मोहो महाकालग्नीतितेतिः ज्वालाकरालवदनो महोल्काकुलवीक्षणः सडा निर्भिन्नमेकौको दंष्ट्राकृव्याप्तदिक्ततडः उच्चभासा गृष्टभूदेशोनिः श्वासत्यक्तविश्वसृट् अन्तर्भ्रमन् जगद्गर्भो नन्दो
ब्रह्मः बालहृत् उग्रो वीरो महाविष्णुर्ज्वलनः सर्वतोमुगः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीमः क्षीरो मालिमहेश्वरः द्वादशादित्यसूडालः कल्पतु मसटाच्चविः हिरण्यकोरः स्थलभिन्नगः सिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्गप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रभूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः गड्गी केडी महेश्वासी कबाली मुसली हली भासी हूली महाभागुर्ज्वरग्नो रोगलुण्डगः मञ्जयोक्षात्रकोदण्डी कृष्णा जिनतरो वडुगो अतीतवेदो वेदान्तोत्तारको ब्रह्मनैष्टिकः अहीनसय न प्रीदः अतिथेयो नको हरिः संवित्प्रियः सामवेद्यो बलिवेस्म प्रतिष्ठितः बलिक्षाळि तपाताब्जो विन्ध्यावळि विमानितः त्रिपादभूमि स्वीकर्ता विश्वरूप प्रदर्शकः त्रुदत्रिविक्रमः चाङ्क्रीनगभिन्नाण्ड गर्भरः पञ्चादवाहिनीताराभवित्रिजगत्रयः विधिसम्मानितः पुण्यो दैत्य योता जयोर्जितः सुरराज्यप्रदः शुक्रमदहृत्सुगतीश्वरः जामग्नयः कुडारिसकार्त वीर्यवितारणः रेणुकाया शिरोहारिदुष्टक्षत्रियमर्दनः वर्षस्फीता नसिलसदनुष्मां ब्रह्मवित्तमः अत्युदग्रः समक्रश नयक्रोतो दुष्टनिग्रहः रविवंश समुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्र प्रियङ्करः ताडकारिः सुबाहुग्नो बलातिबलमन्त्रवान् अहल्यासा भवेचेदि प्रविष्टनजन कालयः स्वयंवरसभा संस्थ ईशसाभ प्रभञ्जनः जानकी परिणेता स जनकादि ससंस्तुतः जमदग्निनिधनूजादयोता योत्यादि भाक्रणिः पितृवाक्यप्रतिबालः सत्यकदराज्यः सलक्ष्मणः ससीदक्षेत्रकूटस्थो भरदाहि दराज्यः कागदर्भप्रहर्ता च दण्डकारण्यवासगः पञ्चवट्यां विकारी स
स्वधर्मपरिपोषकः विराधकागः सत्यमुख्यमुनिसम्मानितः पुमान् इन्द्रसाबतरः खड्गधरः साक्षय सायगः करान्तको दूषणारिस्त्री शिरस्करि पुर्वृषः तदगा शूर्पणगा नासाचेता वल्कलतारगः जडावान् वर्णशालास्तो मारीस बलमर्दगः पक्षिराट्कृतसंवातो रवितेज महाबलः सबर्यानीतबलबुक्कनूमत् परिदूषितः सुग्रीवा भयतो दैत्यकाय क्षेपणबासुरः सप्तदालसमुच्चेत वालिहृत्कविसिंवृतः वायुसूनुक्रो दासे वस्त्यङ्गबम्बः कुशासनः उदन्वतीरगः सुरो विभीषण वरप्रदः चेदुकृतैत्यः प्राप्तलङ्कोऽलङ्कारवान् स्वयम् अधिकाय शिरसेत कुम्भकर्ण विपेतनः दशगण्डशिरोद्वंसी जाम्बवत्प्रमुखावृतः जानकी सह सुरात्यक्षः साकेतसः पुरातनः पुण्यश्लोको वेदवेद्यः स्वामी तीर्थनिवासगः लक्ष्मीसरगा केळिलोलो लक्ष्मीसो लोकरक्षकः देवकी गर्भसम्भूतो यशोदीक्षण लालितः वसुदेवकृतस्तोत्रो नन्दगोप मनोहरः चतुर्भुजः कोमलाङ्को कदा वान्नीलकुन्तलः भूदना प्राणसंहर्ता द्रुणावर्ध विनाशनः गर्गारोपितनामाङ्गो वासुदेवो हयदोक्षजः गोपिकास्तन्यपायि सबलभत् रानुज्योत्युदः वैयाकरणः भूषस्वर्षजित्वत् सवर्धनः क्षीरसारासनरतो तदिपाण्ड प्रमर्दनः नवनीता भगर्ता स नीलनीरत भासुरः आभिरतृष्टदौर्जन्यो नीलपद्मनिपाननः मातृदर्शितविश्वास्य उलूकल निबन्धनः नलकूबरसाबान्तो कोदूलिच्चु रिताङ्गगः कोसङ्गरक्षक श्रीसो बृन्दारण्य निवासगः वत्सान्तगो भगवद्वेषितैत्यां बुधमहानिलः मगाजगरसण्डाग्निः सगड प्राणखण्डः इन्द्रसेव्यः पुण्यकात्रग करजिच्छण्डतीतिदिः ताळभग्वबलासिस काळीय पणिदर्भः नागभग्नि स्तुतिप्रीतः प्रलम्पासुरखण्डनः तावाग्निबलसंहारि बलाहारि कदाग्रजः
कोपाङ्गनासेलचोरः पादो लीला विशारदः वंशगानप्रवीणः स गोपी हस्ताम्बुजार्चितः मुनिवन्यानुरुताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनात्रिसन्तर्ता शङ्करन्तनतमो भगः सदुद्यानविलासी सरासक्रीडा परायणः वरुणापयर्चितो गोपेरार्तिरः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीतः गुब्जायौवनतायगः मुष्टिकोरः प्रहारि च चाणुरोत रतारणः मल्लयुक्ताक्रखण्ड्यसभित्रो बन्धनमोचगः मत्तमादङ्गपञ्जास्यः कंसग्रीवानिकृन्दनः उग्रसेन प्रतिष्ठाता रत्नसिंहासनस्थितः कालनेऽपि कलत्वेषि मुसुकुन्द वरप्रदः साल्वसेवितदुर्धर्षराज्य स्मय निवारणः रुग्मगर्वापहारी स रुक्मिणी नयनोत्सवः प्रत्युम्नजनगः कामे प्रत्युम्नोद्वारकाधिपः मण्ड्याहर्ता महामायो जाम्बवकृतशङ्करः जाम्बूनताम्बरधरो गम्यो जाम्बवती विभुः कालीन्ति प्रदितारामकेलिर्गुज्जा वदंसगः मन्दारसु मनोभास्वान् शशि साभीष्टदायकः सत्राजिन्मानसोल्लासि सत्याजानिः सुभावगः सदतन्वकरः चित्तः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राय प्रातानाक् नचीति विभुः किरीटकुण्डलतरः कल्पपल्लवलालितः वैष्मे प्रणयपाशावान् मित्रविन्दाति पोभयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोता रमानसः प्राग्ज्योतिषादिभत्वंसि तत्सैन्यान्तक रोमृतः भूमे स्तुतो भूरिभोगो भूषणाम्बर संयुतः बहुरामाकृताह्लादो गन्धमाल्या नुलेपनः नारदादृष्टचरितो देवेशो विस्वराट् गुरुः बाणभागवितारसतापज्वर विनाशगः उषोतर्षयिता व्यक्तः शिववाक्तुष्टमानसः मकेशज्वरसंस्तुत्यः शीतज्वरभयान्तकः नुरुकराजोत्तारकस्य पौण्ड्रकादि वदोत्यदः विवितारिच्चलोत्विग्न ब्राह्मणेषु दया भरः जरासन्धबलेपेशे केशितैत्यभयङ्करः चक्री चैत्यान्तक सप्यो राजबन्ध विमोचकः
राजसूय हविर्भोक्ता स्निग्धाङ्गः शुभलक्षणः तानाभक्षणसम्प्रीतः कुशीलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदी मानरक्षः भीष्मद्येयो भक्तवस्यो भीमभोजो दयानिधिः दन्तभक्त्रशिरसेता कृष्णः कृष्णासगः स्वराट् वैजयन्ती प्रमोदी स बर्हिबर्ह विभूषणः पार्थगौरवसन्तानकारितुः शासनान्तगः बुद्धो विचुत्तः सर्वज्ञः कृदुहिं सा विनिन्तगः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममः निराभासो निरामयः जगन्मोहकधर्मी सदिग्वस्त्रो दिक्पदीश्वरः कल्कीं लीच प्रहर्ता स दुष्टनिग्रह कारगः धर्मप्रतिष्ठाकारी स चादुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृत्युगभासगः कामारिः कामकारी स निष्कामः कामितार्थदः भर्गो वरेण्यं सवितुः सार्ङ्गी वैकुण्ठमन्दिरः हयग्रीवः कैडपारिः ग्राहग्नो गजरक्षकः सर्वसंशयविच्छेद सर्वभक्तसमुत्सुकः कबर्ति कामहारी सकलाकाष्ठ संसृतिर्त्रुदिः अनादिप्रमौघजा प्रधानः सन्निरूपः निर्लेपो निहि स्पृहो शङ्को निर्भयो नीतिभारगः निष्प्रश्यो निष्क्रियः शान्तो निष्प्रभञ्जो निधिर्नयः कर्यं यकर्मि विकर्मी स कर्मेप्सुगो कर्मभावनः कर्माङ्गः कर्मविन्यासो महाकर्मि महाव्रती कर्मपुःकर्मफलतः कर्मेशगः कर्मनिग्रहः नरो नारायणो तान्तः कपिलः कामतः सुसीहे दत्ता जप्ता क्षमालावान् कन्दा नेता लयो कदिः शिष्टो द्रष्टा रिवोत्वेष्टा रोष्टा वेष्टा महानडः रोता भूता महायोता श्रद्धावान् सत्यतिः शुभः मन्त्रिमन्त्रो मन्त्रगम्यो मन्त्रकृत् परमन्त्रहृत् मन्त्रपलतो मन्त्रेशो मन्त्रविग्रह मन्त्राङ्को मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरतिः स्थिरीर्विज्ञानः स्थिरप्रज्ञः स्थिरासनः स्थिरयोगः स्थिराधारः स्थिरमार्गः स्थिरागमः
निःसरेयेसो निरिसोग् निरवद्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयगः अनन्तोऽनन्दबाहुरूर नन्दाङ्क्रिर नन्दक्र अनन्तवक्त्रो नन्दाङ्गो नन्तरूपो अयनन्तक्र ऊर्ध्वरेद ऊर्ध्वलिङ्गो हेयोर्ध्वमूर्ध्वोर्ध्वसा गगः ऊर्ध्व ऊर्ध्वात्वरक्षीसख्योर्ध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो नितानं निष्कृतिः कृती मकाननियान् करीमा सूषमा चित्रमालिगः नभस्पृङ्नभसो ज्योतिर्नभस्वान्निर्नभा नभः अपूर्विभुगो प्रभुगो सम्पूर्मकीयान् भूर्भुवाकृतिः महानन्दो महासूरो महोरसिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रतः सत्यपरः सत्यसन्तः सदां करिः सत्येशग सत्यसङ्कल्पग सत्यचारित्रलक्षणः अन्धशरो हयन्तरात्मा परमात्मा सितात्मगः रोचनो रोचमानस्य साक्षी सौरीर्जनादनः मुकुन्दो नन्दनिष्पन्दः स्वर्णबिन्दु पुरन्दरः अरिन्दमः सुमन्दस्य कुन्दमन्ता रगासवान् स्यन्तनारूढचण्डाङ्गो हया नन्दिनन्दनन्दनः अनसूयानन्दनोत्री नेत्रानन्दः सुनन्दवान् सङ्गवान् पङ्कजकरः कुङ्कुमाङ्को जयाङ्कुशः अम्बोजमकरन्दाट्यो निष्भङ्गो गरुभङ्किलः इन्द्रचन्द्ररथचन्द्रोति चन्द्रचन्द्रभासगः उपेन्द्र इन्द्रराजस्य वाकीन्द्रस्य चन्द्रलोचनः प्रत्यक्पराक् परं धाम परमार्थः परात्परः अपार वाक्पारकामि पारावारः परावरः सहस्वानर्तदातास सघनः साहलि जयी तेजस्वी वायुविसीहि तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्क कलाभवान् अम्बोधि सायि भगवान् सर्वज्ञः साम भारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महादुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपको दूरकामी स्वर्गमार्ग निरर्गलः नको नखतरो नागो नागेशो नागबालगः हिरण्मयः स्वर्णरेता हिरण्याचिर्हि रण्यतः
गुणगण्यः चरण्यस्य पुण्यकीर्तिः पुराणगः जन्यभृजन्यसन्नतो दिव्य पञ्चायुधो वसि दौर्जन्यभङ्गः पर्जन्यः सौजन्यनिलयो लयः जलन्तरान्तको भस्मतैत्यनासि महामनः श्रेष्ठस्रवेष्टो त्रातिष्ठो करिष्ठो गरुडध्वजः ज्येष्ठो द्रष्टो वर्चिष्ठो त्राकिज्ञान् प्रणवः पणि सम्प्रदायगरः स्वामी सुरेशो माधवो मधुः निर्निमेषो भीतिर्वेद बलवान् जीवनं बली स्मर्ता श्रोता विगर्ता सत्याता नेता समो समः होदा भूता महावक्ता रन्ता मन्ता कलान्तगः तादाग्रह हयिता माता नियन्ता नन्दवैभवः गोप्ता गोपयिता हन्ता धर्मजागरीता तवः कर्ता क्षेत्रकरः क्षेत्रप्रदः क्षेत्ररज्ञ आत्मवेत् क्षेत्रे क्षेत्रहरः क्षेत्रप्रियः क्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तितो युक्तिदायकः शक्तियुङ् मुक्तिस्कस्रक्विक्सुक्तिराम्नाय सुदिगः धनञ्जयो धनात्यक्षो धनिको धनतादिवः महाधनो महामानी दुर्योत न विमानितः रत्नाकरो रत्नरोषि रत्नगर्भाश्रयः सुशीघि रत्नसानु नितिर्मौळि रत्नभा रत्नगङ्गणः अन्तर्लक्ष्योन्द्रप्यासि चान्दर्येयो जितासनः अन्तरङ्गो दया वांस हयन्तर्मायो महार्णवः सरससिद्धरसिगः सिद्धिः सात्यः सदा करिः आयुः प्रतो महायुष्मानर्षिष्मानोषतिपतिः अष्टश्रीरष्टभागोष्ठगुव्याप्त्यदयसो व्रती अष्टापदः स्वर्णाभोह्यष्टमूर्तिस्थिरिमूर्तिमान् अस्वप्नः स्वप्नगः स्वप्नग सुस्वप्नबलतायगः तुगु स्वप्नध्वंसकोद्भस्तदुर्निमित्तः शिवङ्करः स्वर्णवर्णसम्भाव्यो वर्णितो वर्णसम्मुगः स्वर्णमुखरी धीरशिवत्याद पदाम्बुजः दाक्षायणी वसस्तुष्टो दूर्वासोतृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्ति विभञ्जनः मगाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्तर्भावितः हेमाम्बुजसरः स्नायी श्रीमनोपाविताकृतिः
श्रीप्रदत्ताम्बुभुजस्रक्वि श्रीकेलिके श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकस्य चतुर्भुजः चतुर्सदर्विदस्तीर्थस्नानोत्रो सौख्यप्रदर्शकः अगस्त्यस्तुति सम्पृष्टो दर्शितव्यक्तभावनः कपिलार्चिः कपिलवान् सुस्नातकविपाटनः वृषकविः कविस्वामी मनोन्तः स्थिरितविग्रहः वह्निप्रियोऽर्थसम्भाव्यो जनलोकवितायः वह्निप्रभो वह्नितेजाग शुभाभीष्टप्रदोयमे वारुणक्षेत्रनिलयो वरुणो वारणर्चितः वायुस्थानकृधावासो वायुको वायुसम्पृदः यमान्तकोऽभिजननो यमलोकनिवारणः यमि नाम ग्रगण्यस्य संयमी यमपाविदः इन्तरोत्यानसमीपस्त इन्द्रकृग्विषयः प्रभुः यक्षराट्सरसीवासो अयशस्यनिति कोशकृत् स्वामितीर्थकृतावासः स्वामित्येयो हयतोक्षजः वराहत्यष्टतीर्थाभिसेविताङ्क्रीसरोरुगः पाण्डुतीर्थाभिषेक्ताङ्गो युधिष्ठिरवप्रदः भीमान्तकः कर्णारूढः स्वेदवा हनसक्यवान् नकुलाभयतो मातृसहदेवाभिवन्दितः कृष्णासपदचन्ताता कुन्तीस्तुतिरतोत्तमे नारदातिमुनिस्तुत्यो नित्यकर्म परायणः तर्षितव्यक्तरूपस्य वीणानाद प्रमोदितः षट्कोटितीर्थशर्यावान् देवतीर्थकृताश्रमः बिल्वामलजलस्नाये सरस्वत्यं पुसेवितः तुम्पुरूदकसंस्पर्शजनन सिद्धत मोबगः मत्यस्वमानकूर्मातितीर्थराजग पुराणप्रत् चक्रज्ञेयपदाम्बोजः सङ्गभूषितपादुकः रामतीर्थविहारी स बलभद्र प्रतिष्ठितः जामदग्यन्न सरस्तीर्थजलसे चनदर्भिदः भाभाभगारिकीलालसोस्नातागविनाशनः नभो गङ्गाभिषिक्तस्य नागतीर्थाभिषेकवान् कुमारतारातीर्थस्थो वडुवेशग सुमेकलः वृत्तस्य सुकुमारध्वप्रदः सौन्दर्यवान् सुगे प्रियंबतो मगाकुक्ष्रिक्ष्वागु कुलनन्दनः नीलकोक्षिरतारा पूर्वराग चलनायकः
भरद्वाज प्रतिष्ठावान् बृहस्पति विपावितः अञ्जनाकृत भूचावान् आञ्जनेय करार्चितः अञ्जनात्रिनिवासस्य मुञ्चकेशः पुरन्दरः किन्नरद्वयसम्बन्ति बन्धमोक्षप्रादयः वैगानसमगारम्भो वृषज्ञो वृषाचलः वृषकाय प्रभेता च क्रीडनासार सम्प्रमः सौवर्सलीय विन्यस्तराजो नारायणः प्रियः दुर्मेधो पञ्चगगः प्राज्ञो ब्रह्मोत्सवमाहोत्सुगः भद्राचुरशिरसेता भद्रक्षेत्रे सुभद्रवान् मृगयाक्षेण सन्नागः सङ्गराजन्यदुष्टिदः स्थानोस्थो वैनतेयाङ्कभावितो हयशरीरवान् योगेन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्चटाभास्वद्विमानान्तः स्थितो कुणे विश्वक्षीणकृतस्तोत्रः सनन्तनवरिवृदः साग्नव्याधिनते सेव्यः सुरेशात्यभिवन्दितः सुराङ्गनानृत्यभरो गन्धर्वोत्कायनप्रियः राकेन्दुसङ्काचनगः कोमलाङ्कृसरोरुगः कच्छपप्रदः कुन्दकुल्पगः स्वच्छकूर्परः मेदुरस्वर्णवस्त्राट्यकटीते सस्तमेघलः प्रोलसच्चुरीकाभास्वत्कटिते सह सुभङ्करः अनन्तपद्मजस्ताननाभिर्मौक्तिकमालिगः मन्तारसाम्बेय माले रत्नाभरणसम्पृदः लम्बयज्ञो भवेति चन्द्रश्रीकण्ठलेभवान् वरदो भयद शशक्रे चङ्गिकौस्तुभ दीप्तिमान् श्रीवत्साङ्गितवक्षस्को लक्ष्मी सम्प्रेतहृदत्तडः नीलोद्बलनिपाकारः सोणाम्बोजसमाननः कोटिमन्मथलावण्यचन्द्रिकास्मितपूरितः सुधास्वच्छोर्ध्वपुण्ड्रस्य कस्तूरितिलकाञ्चितः पुण्डरीकेक्षणः स्वच्छो मौलिशोभा विराजितः पद्मस्तः पद्मनाभस्य सोममण्डलकोपुदः वह्निमण्डलगः सूर्यः सूर्यमण्डलसंस्थितः श्रीपतिर्भूमि च निस्सविमलाद्यभिः संवृतः जगत्कुटुम्बजनितारक्षकः कामेदप्रदः अवस्थात्रययन्ता स विस्पतेजस्वरूपवान् ज्ञानप्रतिज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरादिगः ब्रह्माण्डदर्भविव्याप्तो वेङ्कटात्रिकदातरः वेङ्कटात्रिकदातर ॐ नमः इति एवं श्रीवेङ्कटेशस्य कीर्तितं परमात्पुतम्।
नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनम् श्रवणात् सर्वदोषघ्नं रोगघ्नं मृत्युनाशनम् दारिद्र्यभेदनं धैर्यं सर्वैश्वर्यबलप्रदम् कालागिविषविच्छेदि जव्राभस्मार पञ्चनम् शत्रुक्षयकरं राजग्रहपीडा निवारणम् ब्रह्मराक्षस कूष्माण्डभेतालभ यभपञ्चनम् विद्याभिलाक्षि विद्यावान् धनार्थे धनवान् भवेत् अनन्तकल्पजीवी स्यात् युष्कामो महायशः पुत्रार्थे सुगुणान् पुत्रान् लभे तायुष्मदस्ततः संक्रामे शत्रुविजये सभायां प्रतिभाति चेत् दिव्यैर्नाभिभिरेभे स्थूलस्तुवे भोजनाच्छकृत् वैकुण्ठवासी भगवच्चतुर्षो विष्णुसन्निधौ कल्हारभोजानान् मासाद्वितीय इव यक्षराट् नीलोद्बलार्चनात् सर्वराजभोज्यः सदा भवेत् हृदसंस्थिते धैर्नामभिस्तु भूयादृग् विषयो हरिः वाञ्छितार्थं तदा तत्त्वा वैकुण्ठं स प्रयच्छति त्रिसन्ध्यं यो जपेत् नित्यं सम्भोज्य विधिना विपुं त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशो यमे मासादलक्ष्मी नासग स्यात् विमासात् स्यान्नरेन्द्रः त्रिमासान् मगधैश्वर्यं ततः सम्भाषणं भवेत् मासं पठन्यो न कर्मपूर्तिं स समवाप्नुयात् मार्गभ्रष्टस्य सन्मार्गं कथस्वगा स्वं स्वकीयगम् साञ्चल्यचित्तो साञ्चल्यं मनस्वात्यं सकच्छति आयुरारोग्यमैश्वर्यं ज्ञानानं मोक्षं स विन्दति सर्वान् कामान् नवाप्नोति शाश्वतं सपदं तथा सत्यं सत्यं पुनः सत्यं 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 न संशयः इति श्रीवेङ्कटेशसहस्रनाम स्तोत्रं समाप्तम्।